श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं सप्तविंशः सर्गः प्रस्रवणगिरिगुहां प्राप्तो रामस्तत्र स्वनिवासानुगुणं सम्पदं दृष्ट्वोवास कदाचित् चन्द्रदर्शनात् युद्दीपनैरुहि पितानङ्गतापं रामं लक्ष्मणः समाश्वासयति अभिषिक्ते तु सुग्रीवे प्रविष्टे वानरे गुहाम् आजघाम सह भ्रात्रा रामः प्रस्रवणं गिरिम् शार्दूलमृगसन्दृष्टं सङ्गुष्ठं सिंहैर्भीमरवैर्वृतं नानागुल्मलतागूढं बहुपादपसङ्कुलं वृक्षवानरगोपुच्छैः मार्जारैश्च निषेवितं मेघराशिनिभं शैलं नित्यं शुचिकरं शिवं तस्य शैलस्य शिखरे महतीमायतां गुहां प्रत्यगृह्णत वासार्थं रामः सौमित्रिणा सह कृत्वा च समयं रामः सुग्रीवेण महानगः कालयुक्तं महद्वाक्यम् उवाच रघुनन्दनः विनीतं भ्रातरं भ्राता लक्ष्मणं लक्ष्मीवर्धनम् इयं गिरिगुहा रम्या विशाला युक्तमारुता अस्यां वत्स्याम सौमित्रे वर्षरात्रमरिन्दम गिरिशृङ्गमिदं रम्यम् उत्तमं पार्थिवात्मज श्वेताभिः कृष्णताम्राभिः शिलाभिरुपशोभितं नानाधातुसमाकीर्णं नदीदर्दुर्रसंयुतं विविधैः वृक्षपषण्डैश्च चारुचित्रलतायुतं नानाविहकसन्दुष्टं सङ्गुष्टं मयूरवरणादितं मालतीकुन्दतु गुल्मैश्च सिन्धुवारैः शिरीषकैः कदम्बार्जुन सर्जैश्च पुष्पितैरुपशोभितम् इयं च नलिनी रम्या पुल्लपङ्कजमण्डिता नातिदूरे गुहायानौ भविष्यति नृपात्मजः नातिदूरे गुहायानौ भविष्यति नृपात्मज प्रागुद कप्रवणे देशे गुहा साधु भविष्यति पञ्चाच्चैवोन्नता सौम्य निवातेयं भविष्यति गुहाद्वारे च सौमित्रे शिला समतला शिवा कृष्णा चैवायता चैव भिन्नाञ्जन च योपमां गिरिशृङ्गमिदं तात पश्य चोत्तरत शुभं भिन्नाञ्जनचयाकारम् अम्बोधरमिवोदितं दक्षिणस्यापमपि दिशि स्थितं श्वेतमिवाम्बरं कैलासशिखरप्रख्यं नानाधातुविराजितं प्राचीनवाहिनीं चैव नदीं वृषमकर्दमां गुहाया परतः पश्य त्रिकूटे जाह्नवीमिव चन्दनैस्तिलकैस्तमालैरतिमुक्तकैः पद्मकैः सरलैश्चैव अशोकैश्चैव शोभितां वानीरैस्तिमिदैश्चैव बहुलैः केतकैरपि हिन्दालैस्तिनिवशैर्नीपैर् वेतसैकृतमालकैः धीरजैः शोभिता भाति नानारूपैस्ततस्ततः वसनाभरणोपीता प्रमदेवाभ्यलङ्कृता शतशः पक्षिसङ्गैश्च नानानादविनादिता एकैकमनुरक्तैश्च चक्रवाकैरलङ्कृता पुलिनैरतिरम्यैश हंससारससेविता
प्रहसन्त्येव बात्येषा नानारत्नसमन्विता क्वचिन्नीलोत्पलैः छन्ना भाति रक्तोत्पलैः क्वचित् क्वचिदा भाति शुक्लैश्च दिव्यैः कुसुम दिव्यैः कुमुद कुड्मलैः पारिप्लव शतैर्जुष्टा बर्हिकौञ्च विनादिता रमणीया नदी सौम्या मुनिसङ्गनिषेविता पश्य चन्दन वृक्षाणां पङ्क्ति सुरुचिरा इव ककुभानां च दृश्यन्ते मनसैवादिता समम् अहो सुरमणीयोऽयं देशशत्रुनिषूदन दृढं रस्याव सौमित्रे साध्वत्र निवसावहे इतश्च नातिदूरे सा किष्किन्धा चित्रकानना सुग्रीवस्य पुरी रम्या भविष्यति नृपात्मज गीतवादित्र निर्घोषः श्रूयते जयताम्बर नदतां वानराणां च मृदङ्गाडम्बरैः सह लब्ध्वा भार्यां कपिवरः प्राप्य राज्यं सुहृद्वृतः ध्रुवं नन्दति सुग्रीव सम्प्राप्य महतीं श्रियम् इत्युक्त्वा न्यवसत् तत्र राघवः सह लक्ष्मणः बहुदृश्य दरी कुञ्जे तस्मिन् प्रस्रवणे गिरौ सुसुके हि महत् बहुद्रव्ये तस्मिन् हि धरणीधरे वसतस्तस्य रामस्य रतिरल्पापि नाभवत् कृतां हि भार्यां स्मरतः प्राणेभ्योऽपि गरीयसीम् उदयां युदितं दृष्ट्वा शशाङ्कं ससे विशेषतः अविवेशनतं निद्रा निशासुशयनं गतं तत्समुत्तेन शोकेन बाष्पोपहत चेतनं तं शोचमानं काकुत्स्थं नित्यं शोकपरायणं तुल्यदुःखो ब्रवीत् ब्रवीद्धाता लक्ष्मणोऽनुनयं वचः अलं वीरव्यथां गत्वा न त्वं शोचितुमर्हसि शोचतो ह्यवसीतन्ति सर्वतार विदितं हिते भवान् क्रियापरो लोके भवान् देवपरायणः आस्तिको धर्मशीलस्य व्यवसायी च राघव नह्यव्यवसितः शुद्रं क्षुत्रम् राक्षसं तं विशेषतः समर्थस्थं रणे हन्तुं विक्रमे जिह्मकारिणं समुन्मूल्य शोकं त्वं व्यवसायं स्थिरीकुरु ततः सपरिवारं तं राक्षसं हन्तुमर्हसि पृथिवीमपि काकुत्स्थ समागरवनाचलां परिवर्तयितुं शक्तः किं पुनस्तं हि रावणं शरत्कालं प्रतीक्षस्व प्रावृत्कालो यमागतः ततः सराष्ट्रं सगणं रावणं तं वदिष्यसि अहं तु खलु ते वीर्यं प्रसुप्तं प्रतिबोधये दीप्तैराहुतिभिस्काले भस्मच्छन्नमिवानलम् लक्ष्मणस्य हि तद्वाक्यं प्रतिपूज्य हि तं शुभं राघवसुहृतं स्निग्धम् इदं वचनमब्रवीत् वाच्यं यदनुरक्तेन स्निग्धेन च हितेन च सत्यविक्रमयुक्तेन तदुक्तं लक्ष्मणत्वया एष शोकपरित्यक्तः सर्वकार्यावसाधकः विक्रमेश्वप्रतिहितम् प्रतिहतं तेजः प्रोत्साहयाम्यहं शरत्कालं प्रतीक्षिष्ये स्थितोऽस्मि वचने तव सुग्रीवस्य नदीनां च प्रसादमनुपालयन् अपकारेण वीरस्तु प्रतिकारेण युज्यते अकृतज्ञो प्रतिकृतो हन्ति सत्त्ववतां मनः तदेव युक्तं प्रणिधाय लक्ष्मणः कृताञ्जलिस्तत्परिपूज्य प्रतिपूज्य भाषितम् उवाच रामं स्वपि रामदर्श
दर्शनं प्रदर्शयन् दर्शनमात्मनः शुभम् यतोक्तमेतत्तव सर्वमीश्वितं नरेन्द्रकर्ता न चिरार्तु वानरः शरत् प्रतीक्ष क्षमतामिमं भवान् जलप्रपातं रिपुन्निग्रहे धृतः नियम्य कोपं परिपाल्यतां शरस् अक्षमस्व मासां चतुरो मया सह वसाचलेऽस्मिन् मृगराजसेविते संवर्तयन् शत्रुवधे समर्थः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे सप्तविंशः सर्गः।